नमो भवाय शरवाय रुद्राय वरदाय च पशूनां पदये नित्यम् उग्राय च कपरदिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मख्नाय नमस्ते मखघातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेदसे विलोहिताय धूम्राय व्याधिने न पराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सटिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चवक्त्राय